भविष्यपुराणम् उत्तरपर्व 150-अधिकशततमोऽध्यायः। प्रत्यक्षधेनुदानविधिवर्णनम्। युधिष्ठिरोवाच श्रुतपुराणविषयस्त्वत्प्रसादान्मयाच्युत संसारासारतां ज्ञात्वा श्रुतश्च व्रतविस्तरः भूयश्च श्रोतुमिच्छामि दानमाहात्म्यमुत्तमम् किं दीयते कदा कृष्ण केनोपायेन शंसमे नहि दानात् परतरम् अन्यदस्तीति मे मतिः धनं धनवतां किञ्चित् आहार्यं राजतस्करैः। श्रीकृष्णोवाच अनिश्चितं निधानं यत् अप्रयुक्तं च वर्धते अनीतं याति चाध्वानं धनं विप्रकरार्पितं किं कायेन सुपुष्टेन बलिना चिरजीविना यन्न सत्त्वोपकाराय तज्जीवितमनर्थकम् ग्रासादर्धमपि ग्रासमर्थिभ्यः किं न दीयते इच्छानुरूपो विभवः कदा कस्य भविष्यति एकस्मिन् अप्यतिक्रान्ते दिने दानविवर्जिते दस्युभिर्मुषितश्चैव दिवारात्रौ च शोचति यस्य त्रिवर्गशून्यानि दिनान्यायान्ति यान्ति च स लोहकारभस्त्रेव श्वसन्नपि न जीवति यैर्न दत्तं न च हुतं न तीर्थे मरणं कृतं हिरण्यमन्नमुदकं ब्राह्मणेभ्यो न चार्पितं दीनानिरशनारुक्षाः कपालाङ्कितपाणयः ते दृश्यन्ते महाराज जायमाना पुनः आयासशतलब्धस्य प्राणेभ्योऽपि गरीयसः गतिरेकैव वित्तस्य दानमन्यविपत्तयः नोपभोगै क्षयं यान्ति न प्रदानै समृद्धयः पूर्वार्जितानामन्यत्र सुकृतानां परीक्षयात् अदृष्टपरतत्त्वोऽपि पात्रेभ्यो विसृजेद्धनं यस्मान्मृतस्य तन्नास्ति तस्मात् सांशयिकम्बरम् दानानि बहुरूपाणि कथयामि तवानघ व्यासवाल्मीकिमन्वाद्यैः कथितानि पुरा मम किञ्चित् व्रतं यत्क्रियते पूज्यते च त्रिलोचनः दीयते यच्च विप्रेभ्यः एतज्जन्मत्तरो फलम्। युधिष्ठिरोवाच ब्राह्मणप्रीणनार्थाय केशवस्य शिवस्य च यानि दानानि देयानि तान्याचक्ष्य यदोत्तमा येन चैव विधानेन दानं पुण्यसुखावहम् एहि कामुष्मिकावाप्तिं करोति न हि हन्यते। श्रीकृष्णोवाच त्रीण्याहोरति दानानि गावपृथ्वी सरस्वती आसप्त
तमं पुनन्त्येते दोहवाहनवेदनैः। गोदानमादौ वक्ष्यामि प्रत्यक्षक्रमयोगतः येन चैव विधानेन अन्योनाधिकविस्तरम्। युधिष्ठिरोवाच देया किं लक्षणा गावः काश्च राजन् विवर्जिताः कीदृशाय प्रदातव्या न देया कीदृशाय वै। श्रीकृष्णोवाच तरुणी रूपसम्पन्ना सुशीला च पयस्विनी न्यायार्जिता सवत्सा च प्रदेया श्रोत्रियाय गौः। वृद्धा सरोगाहीनाङ्गी वन्ध्या दुष्टा मृतप्रजा दूरस्थान्यायलब्धा च देया गौर्न कथञ्चन। सा दत्तैव हरेत् पापं श्रोत्रियायायिताग्नये अतिथिप्रियाय दान्ताय धेनुं दद्याद्गुणाधिके। अकुलीनाय मूर्खाय लब्धाय पिशोनाय च हव्यकव्यव्यपेताय न देया गौ कथञ्चन। श्रीकृष्णोवाच पुण्यं दिनम् अथ साध्ये स्नात्वा तर्प्ये पितॄंस्तथा घृतक्षीराभिषेकं च कृत्वा विष्णो शिवस्य च समभ्यर्च्य यथा न्यायं पुष्पादिभिरनुक्रमात् उदङ्मुखीं प्राङ्मुखीं वा गृष्टिं कृत्वा पयस्विनीं सवत्सां वस्त्रसंवीतां सितयज्ञोपवीतिनीं स्वर्णशृङ्गीं रौप्यखुरां कांस्यदोहनकान्वितां शक्तितो दक्षिणायुक्तां ब्राह्मणाय निवेदयेत्। पुच्छे कृष्णाजिनं देयं गां पुच्छे करेणं करे अश्वं सदा सुकर्णे वा दासीं शिरसि दापयेत्। गावो ममाग्रतः सन्तु गावो मे सन्तु पृष्ठतः गावो मे हृदये सन्तु गवां मध्ये वसाम्यहं प्रदक्षिणां ततः कृत्वा धेनुं द्विजवरायताम् इमां च प्रतिगृह्णीष्व धेनुर्दत्ता मया तव एवमुच्चार्य तं विप्रं देवेशं परिकल्पयेत्। अनुव्रजेच्च गच्छन्तं पदान्यष्टौ नराधिप अनेन विधिना धेनुं यो विप्राय प्रयच्छति। सर्वकामसमृद्धात्मा स्वर्गलोकं स गच्छति। सप्तपूर्वान् सप्तपरान् आत्मानं चैव मानवः सप्तजन्म कृतात् पापान् मोचयत्येव निपते। पदे पदेष्वमेधस्य घोषतस्य च मानवः फलमाप्नोति राजेन्द्र दक्षायैवं जगौ हरिः। सर्वकामप्रदा सा स्यात् सर्वकालेषु पार्थिव भवत्यसौ पापहरा यावदिन्द्राश्चतुर्दश सर्वेषामेव पापानां कृतानामपि जानता।
प्रायश्चित्तमिदं प्रोक्तम् अनुतापोपबृंहितम् सर्वेषामेव दानानाम् एकजन्मानोगं फलम् ब्राह्मणे क्षत्रियैर्वैश्यैः शूद्रैश्चान्यैश्च मानवैः लोककामगमाप्राप्ता दत्वैतद्विधिना नृप गोभ्योऽधिकं जगति न परमस्ति किञ्चित् दानं पवित्रमिति शास्त्रविदो वदन्ति दानं पवित्रमिति शास्त्रविदो वदन्ति तत्सम्पद सुरसदश्च समीहमाणैर्देया सदैव विधिना द्विजपुङ्गवाय देया सदैव विधिना द्विजपुङ्गवाय इति श्रीभविष्ये महापुराण उत्तरपर्वणि श्रीकृष्णयुधिष्ठिरसंवादे प्रत्यक्षधेनुदान व्रतविधिवर्णनं नामैकपञ्चाशत् उत्तरशततमोऽध्यायः।